ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो उवच्छायाणम् नमो लोय सवसाहूणम् ऐसो पञ्च नमोकारो सर्वपावपणासनो मङ्गलानं च सव्रेसिं परमं ह वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो उवच्छायाणम् नमो लोय सवसाहूणम् ऐसो पञ्च नमोकारो सर्वपावपणासनो मङ्गलानं च सव्रेसिं परमं ह वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो उवच्छायाणम् नमो लोय सवसाहूणम् ऐसो पञ्च नमोकारो सर्वपावपणासनो मङ्गलानं च सव्रेसिं परमं ह वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो उवच्छायाणम् नमो लोय सवसाहूणम् ऐसो पञ्च नमोकारो सर्वपावपणासनो मङ्गलानं च सव्रेसिं परमं ह वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो उवच्छायाणम् नमो लोय सवसाहूणम् ऐसो पञ्च नमोकारो सर्वपावपणासनो मङ्गलानं च सव्रेसिं परमं ह वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो उवच्छायाणम् नमो लोय सवसाहूणम् ऐसो पञ्च नमोकारो सर्वपावपणासनो मङ्गलानं च सव्रेसिं परमं ह वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो उवच्छायाणम् नमो लोय सवसाहूणम् ऐसो पञ्च नमोकारो सर्वपावपणासनो मङ्गलानं च सव्रेसिं परमं ह वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो उवच्छायाणम् नमो लोय सवसाहूणम् ऐसो पञ्च नमोकारो सर्वपावपणासनो मङ्गलानं च सव्रेसिं परमं ह वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो
उवच्छायाणम् नमो लोय सवसाहूणम् ऐसो पञ्च नमोक्कारो सर्वपावपणासनो मङ्गलानं च सव्रेसिम् परमं ह वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो उवच्छायाणम् नमो लोय सवसाहूणम् ऐसो पञ्च नमोक्कारो सर्वपावपणासनो मङ्गलानं च सव्रेसिम् परमं ह वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो उवच्छायाणम् नमो लोय सवसाहूणम् ऐसो पञ्च नमोक्कारो सर्वपावपणासनो मङ्गलानं च सव्रेसिम् परमं ह वै मङ्गलम्